श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं द्व्यधिकशततमः सर्गः। लक्ष्मणेन तु तद्वाक्यं मुक्तं श्रुत्वा स राघवः सन्दधे परवीरघ्नो धनुरादाय वीर्यवान् रावणाय शरान् घोरान् विससर्ज समूमुखे। अथान्यं रथमास्थाय रावणो राक्षसाधिपः अभ्यदावत काकुत्स्थं स्वर्भानुरिव भास्करं दशग्रीवो रथस्थस्तु रामं वज्रोपमैः शरैः। आजघान महाशैलं दाराभिरिव तोयदः दीप्तपावक सङ्काशैः शरैः काञ्चन भूषणैः। अभ्यवर्षद्रणो रामो दशग्रीवं समाहितः भूमौ स्थितस्य रामस्य रथस्तस्य च राक्षसः। न समं युद्धमित्याहुर्देवगन्धर्व किन्नराः। ततो देववर श्रीमान् श्रुत्वा तेषां वचोमृतम् आहूय मातलिं शक्रो वचनं छेदमब्रवीत्। रथेन मम भूमिष्ठं शीघ्रं याहिरगुतमम् आहूय भूतलं यातः गुरुदेवहितं महत्। इत्युक्तो देवराजेन मातलिर्देवसारथिः प्रणम्य शिरसा देवं ततो वचनमब्रवीत्। शीघ्रं यास्यामि देवेन्द्र सारथ्यं च करोम्यहं ततो हयैश्च संयोज्य हरितैः स्यन्दनोत्तमं। ततः काञ्चन चित्राङ्गः किङ्किणीशतभूषितः तरुणादित्यसङ्काशो वैदूर्य मम कुबरः। सदश्वै काञ्चन पीडैर्युक्तश्वेतप्रकीर्णकैः हरिभिः सूर्यसङ्काशै हेमजालविभूषितैः। वेणुध्वज श्रीमान् देवराजरथोवरः देवराजेन सन्दिष्टो रथमारुह्य मातलिः। अभ्यवर्तत काकुत्स्थम् अवतीर्य त्रिविष्टपात् अब्रवीत् च तदा रामं सप्रतोदो रथे स्थितः। प्राञ्जलिर्मातलिर्वाक्यं सहस्राक्षस्य सारथिः सहस्राक्षेण काकुत्स्थ रथोऽयं विजयायते। दत्तस्तव महासत्त्व श्रीमन् शत्रुनिबर्हन इदमैन्द्रं महच्छापं कवचं चाग्निसन्निभं शारा चादित्यसङ्काशाः शक्तिश्च विमला शिवा। आरुह्येमं रथं वीर राक्षसं जहि रावणं मया सारथिना देव महेन्द्र इव दानवान्। इत्युक्त सम्परिक्रम्य रथं तमभिवाद्य च आरुरोह तदा रामो लोकान् लक्ष्म्या विराजयन्। तद्भभौ चाद्भुतं युद्धं द्वैरथं रोमहर्षणं रामस्य च महाबाहो रावणस्य च रक्षसः। स गान्धर्वेण गान्धर्वं दैवं दैवेन राघवः। अस्त्रं राक्षसराजस्य जघान परमास्त्रवेत् अस्त्रं तु परमं घोरं राक्षसं राक्षसाधिपः। ससज्ज परमक्रुद्धः पुनरेव निशाचरः ते रावणधनुर्मुक्ताः शरा काञ्चन भूषणाः। अभ्यवर्तन्त काकुत्स्थं सर्पा भूत्वा महाविशाः ते दीप्तवदनादीप्तं वमन्तो ज्वलनं मुखैः। राममेवाभ्यवर्तन्त व्याधितास्य भयानकाः तैर्वा सुग्री तैर्वा तैर्वा
समपश्यैः दीप्तभोगैर्महाविषैः दिशश्च सन्तताः सर्वा विदिशश्च समावृताः तान् दृष्ट्वा पन्नगान् रामः समापतत आहवे अस्त्रं गारुत्मतं घोरम् प्रादुश्चक्रे भयावहं ते राघवधनुर्मुक्ता रुक्मपुङ्गाशिखिप्रभाः सुपर्णा काञ्चना भूत्वा विचेरुः सर्पशत्रवः ते तान् सर्वान् शरान् जघ्नुः सर्परूपान् महाजवान् सुपर्णरूपा रामस्य विशिका कामरूपिणः अस्त्रे प्रतिहते क्रुद्धो रावणो राक्षसाधिपः अभ्यवर्षत् तदा रामम् घोराभिः शरवृष्टिभिः ततः शरसहस्रेण राममक्लिष्टकारिणम् अर्दयित्वा शरौघेण मातलिं प्रत्यविध्यत चिच्छेदकेतुमुद्दिश्य शरेणैकेन रावणः पातयित्वा रथोपस्थे रथात् केतुं च काञ्चनम् ऐन्द्रानपि जगानाशान् शरजालेन रावणः विषेदुर्देवगन्धर्वचारणां दानवैः सह राममार्यं तदा दृष्ट्वा सिद्धाश परमर्षयः व्यतिता वानरेन्द्राश बभूवुः सविभीषणाः रामचन्द्रम् असं दृष्ट्वा ग्रस्तं रावण राहुणा प्राजापत्यञ्च नक्षत्रं रोहिणीं शशिनः प्रियां समाक्रम्य बुधस्तस्थौ प्रजानामहिताव सधूप परिवृत्तोर्मिः प्रज्वलन्निव सागरः उत्पपात तदा क्रुद्धः सपृशन्निव दिवाकरम् शास्त्रवर्ण सपुरुषो मन्दरश्मीर् दिवाकरः अदृश्यत कबन्धाङ्कः संसक्तो धूमकेतुना कोसलानां च नक्षत्रं व्यक्तामिन्द्राग्नि इन्द्राग्निदैवतम् आहत्याङ्गारकस्तौ विशाखामपि चाम्बरे दशास्यो विंशतिभुजः प्रगृहीतशरासन अदृश्यत दशग्रीवो मैनाकैव पर्वतः निरस्यमानो रामस्तु दशग्रीवेण रक्षसा नाशक्रोधभिसन्धातुं सायकान् रणमूर्धनीं सकृत्वा भ्रकुटिं क्रुद्धः किञ्चित् संरक्तकोलोचनः जगामसुमहाक्रोधं निर्दहन्निव राक्षसान् तस्य क्रुद्धस्य वदनं दृष्ट्वा रामस्य धीमतः सर्वभूतानि वित्रेसुः प्राकम्पत च मेदिनी सिंहशार्दूलवाञ्छैलः सञ्चचाल चलद्रुम बभूव चापि क्षुभितः समुद्रसरितां पतिः खराशखरनिर्घोषा गगने परुषादन् गणाः औत्पातिकाश्च नर्दन्तः समन्तात् परिचक्रमुः रामं दृष्ट्वा सुसंकृद्धम् उत्पाताश्चैव दारुणान् वित्रेषु सर्वभूतानि रावणस्याभवद्भयम् विमानस्तास्तदा देवा गन्धर्वाश्च महोरगाः ऋषिदानवदैत्याश्च गरुत्मन्तश्च केसराः
ददृशुस्ते तदा युद्धं लोकसंवर्त संस्थितं नाना प्रहरणै भीमैः शूरयोः संप्रयुध्यतोः ऊचु सुरासुरा सर्वे तदा विग्रहमागताः प्रेक्षमाणा महायुद्धं वाक्यं भक्त्या प्रहृष्टव दशग्रीवं जयेत्याहुरसुरा समवस्थिताः देवा राममथोचुस्ते त्वं जयेति पुनः पुनः एतस्मिन्नन्तरे क्रोधाद् राघवस्य च रावणः प्रहर्तु कामो दुष्टात्मा स्पृशन् प्रहरणं महत् वज्रसारं महानादं सर्वशत्रुनिबर्हनं शैलशृङ्गनिभैः कूटैः चित्तदृष्टिभयावहं मधु सधूममिव तीक्ष्णाग्रं युगान्ताग्निचयोत्पमम् अतिरौद्रमनासाद्यं कोलन् कालेनापि दुरासदम् त्रासनं सर्वभूतानां दारणं वेदनं तथा प्रदीप्तैव रोषेण शूलं जग्राह रावणः तत्फूलं परमक्रुद्धो जग्राह युधि वीर्यवान् अनीकैः समरे शूरैः राक्षसैः परिवारितः समुद्यम्य महाकायो ननाद युधि भैरवम् संरक्तनयनो रोषात् स्वसैन्यम् अभिहर्षयन् पृथिवीं चान्तरिक्षं च दिशश्च प्रदिशस्तता प्राकम्पयत्तदा शब्दो राक्षसेन्द्रस्य दारुणः अतिकायस्य दादेन तेन तस्य दुरात्मनः सर्वभूतानि वित्रिसुः वित्रेसुः सागरश्च प्रचुक्षुभे सगृहीत्वा महावीर्यः शूलं तद्रावणो महत् विनद्य सुमहानादं रामं परुषमब्रवीत् शूलोऽयं वज्रसारस्ते रामरोषान्मयोद्यतः तव भ्रातृसहायस्य सम्यक् प्राणान् हरिष्यति रक्षसामद्य शूराणां निहतानां च मुखे त्वां निहत्य रणश्लाघी करोमि तरसा समं तिष्ठेदानीं निहन्मि त्वामेष शूलेन राघव एवमुक्त्वा सचिक्षेप तच्छूलं राक्षसाधिपः तद्रावणकरान्मुक्तं विद्युन्मालासमावृतम् अष्टघण्टं महानादं वियद्गतमशोभतम् तच्छूलं राघवो दृष्ट्वा ज्वलन्तं घोरदर्शनं ससर्ज विशिकान् रामं चापमायम्य वीर्यवान् आपतन्तं शरैर्घेन वारयामास राघव उत्पतन्तं युगान्ताग्निं जलौघैरिव वासवः निर्दधाः सतान् बाणान् रामकार्मुकनिस्तृतान् रावणस्य महान् शूलः पतङ्गानिव पावकः तान् दृष्ट्वा भस्मसाद्भूतात् शूलसंस्पर्श चूर्णितान् सायकानन्तरिक्ष अन्तरिष्ठान् राघव क्रोधमूर्छितः सतां मातलिना नीतां शक्तिं वासव सम्मतां जग्राह परमक्रुद्धो राघवो रघुनन्दनः सातोलिता बलवता शक्तिर्घण्टा कृतस्त्वना नभः प्रज्वालयामास युगान्तोल्केव सप्रभा साक्षिप्ता राक्षसेन्द्रस्य तस्मिन् शूले पपातः साक्षिप्ता राक्षसेन्द्रस्य तस्मिन् शूले पपातः भिन्नशक्त्या महान् शूलो निपपातगतद्युतिः
निर्बिभेद ततो बाणैर्हयन हयानस्य महाजवान् रामक्षिप्तैर्महावेगैः अजिग्मगैः निर्बिभेदोरसीद तदा रावणं निशितैः शरैः राघवः परमायत्तो ललाटे पत्रिभिस्त्रिभिः सशरैर्भिन्न सर्वाङ्गो गात्र प्रमृत शोणितः राक्षसेन्द्र समूहस्थः फुल्लशोकैवा बभौ स रामं बाणैरतिविद् अतिविद्धर गात्रो निशाचरेन्द्र क्षतजाद्र गात्र जगाम खेदं च समाज मध्ये क्रोधं च चक्रे सुभृशं तदानीम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे द्वयतिक शततमः सर्गः।